अथ श्री ललिता सहस्रनामावली। अधन्यासः। अस्य श्री ललिता सहस्रनाम स्तोत्रमाला मन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप् छन्दः श्री ललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटेति बीजम् मध्यकूटेति शक्तिः शक्तिकूटेति कीलकम् श्री ललिता महात्रिपुर सुंदरी प्रसाद सिद्धि द्वारा चिंतित फलवाप्त्यर्थे जपे विनियोगः। सिंदूरारुण विग्रहं त्रिनयनां माणिक्यमौली स्फुरत् तारानायक शेखरां स्मितमुखी मापीनवक्षोरुहाम् पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतिं सौम्यां रत्नघटस्थ रक्तचरणां ध्यायेत् परामम्बिकाम्। अरुणा करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैरहमित्यमेव विभावये भवानीम्। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसत् हेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं। सकुङ्कुमविलेपना मलिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेद् अम्बिकाम्। अध श्री ललिता सहस्रनाम स्तोत्रम्। ओम श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्ड सम्भूता देवकार्य समुद्यता उद्यद्भानु सहस्राभा चतुर्बाहु समन्विता रागस्वरूप पाषाढ्या क्रोधाकारङ्कुशोज्ज्वला मनोरूपेक्षुको दण्डा पञ्चतन्मात्रसायका निजारूप प्रभापूर मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्र विभ्राज दलीकस्थलशोभिता मुखचन्द्र कलङ्काभ मृगनाभिविशेषिका वदन स्मरमाङ्गल्य गृहतोरणचल्लिका वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभ नासादण्ड विराजिता ताराकान्ति तिरस्कारी नासाभरणभासुरा कदम्ब मञ्जलि क्लुप्त कर्णपूर मनोहरा ताटङ्क युगलीभूत तपनोडूपमण्डला पद्मराग शिलादर्श परिभावी कपोलभुः नवविद्रुमबिम्बश्री न्यक्कारी रदनच्छदा शुद्धविद्याङ्कुराकाश द्विजपङ्क्तिद्वयोज्ज्वला कर्पूर विटिकामोद समाकर्षी दिगन्तरा निज सल्लापमाधुर्य विनिर्भिर्सितगच्छभि मन्दस्मित प्रभापूर मज्जत्कामेश मानसा अनाकलित सादृश्य चिबुकश्री विराजिता कामेश बद्धमाङ्गल्य सूत्रशोभितकन्धरा कनकाङ्गद केयूर कमनीय भुजान्विता रत्नग्रीवेय चिन्ताक लोलमुक्ता फलान्विता कामेश्वर प्रेमरत्न मणिप्रतिपणस्तनि नाभ्याल वालरोमाली लताफल कुचद्वयी लक्षरोम लताधार तासमुन्नेय मध्यमां स्तनभार दलन्मध्य पट्टबन्ध वलित्रया अरुणारुणकौसुम्भ। वस्त्रभास्वत्कटीतटी रत्नकिङ्कणिकारम्य रशनादामभूषिता कामेश ज्ञात सौभाग्य मार्दवोरुदयान्विता माणिक्य मुकुटाकार जानुद्वय विराजिता इन्द्रगोप परिक्षिप्त स्मरतूणाभजङ्गिका गूढगुल्फा कूर्मपृष्ठ जयिष्णु प्रपदान्विता नखदीधीत सच्छन्न नमज्जन्न तमोगुणा पदद्वय प्रभाजाल पराकृत सुरोरुहा शिञ्जान मणिमञ्जीर मण्डित श्रीपदाम्बुजा मराली मन्दगमना महालावण्यशेवधिः सर्वारुणा नवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरु मध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माट्टवी संस्था कदम्बवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी देवर्षि गणसंघात स्तूयमानात्मवैभवा भण्डासुरवदोद्युक्त शक्तिसेना समन्विता संपत्करी समारूढ सिंधूर व्रज सेविता अश्वारूढा धिष्ठिताश्व कोटि कोटिभिरावृता चक्रराज रथारूढ सर्वायुध परिष्कृता गेय चक्र रथारूढ मंत्रिणी परिसेविता किरीचक्र रथारूढ दण्डनाथा पुरस्कृता ज्वालामालिनिकाक्षिप्त वह्नि प्राकार मध्यगा भण्ड सैन्य वदोद्युक्त शक्ति विक्रम हर्षिता नित्या पराक्रमाटोप निरीक्षण समुत्सुका भण्डपुत्र वदोद्युक्त बाला विक्रम नन्दिता मन्त्रिण्यम्बा विरचित विषङ्ग वदतोषिता विशुक्र प्राणहरण वाराही वीर्यनन्दिता कामेश्वर मुखालोक कल्पित श्री गणेश्वरा महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणि कराङ्गुली नखोत्पन्न नारायण दशाकृतिः महापाशुपतस्राग्नि निर्दग्धा सुरसैनिका कामेश्वरास्त्र निर्दग्ध सभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देवसंस्तूत वैभवा हर नेत्राग्निसन्दग्ध कामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैक स्वरूप मुखपङ्कजा कण्ठाधः कटिपर्यन्त मध्यकूट स्वरूपिणी शक्तिकूटैतकापन्न कट्यधो भागधारिणी मूलमन्त्रात्मिका मूल कूटत्रय कलेबरा कूलामृतैकरसिका कूलसङ्केतपालिनी कूलाङ्गना कुलान्तास्था कूलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकूला समयान्तस्था समयाचार तत्परा मूलाधारैक निलया ब्रह्मग्रन्थि विभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थि विभेदिनी सहस्राम्बुरजारूढा सुधासार विवर्षिणी तडिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्ति कुण्डलिनी विसतन्तुतनीयसी भवानी भावनागम्या भवारण्य कुठारिका भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरचन्द्र निभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकार निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा निष्कलङ्का निरूपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा महता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निः संशया संशयग्नि निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तूला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचार शमिनी दोषवर्षिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्व मंगला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमंत्र स्वरूपिणी सर्वयंत्रात्मिका सर्व तंत्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातंत्रा महामंत्रा महायंत्रा महासना महायाग क्रमाराध्य महाभैरव पूजिता महेश्वर महाकल्प महातांडव साक्षिणी महाकामेश महिषी महात्रिपुर सुंदरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्ठी कलामयी महाचतुष्षष्ठिकोटि योगिनी गणसेविता मनोविद्या चंद्रविद्या चंद्रमंडल मध्यगा चारुरूपा चारुहासा चारुचंद्र कलाधरा चराचर जगन्नाथा चक्रराज निकेतना पार्वती पद्मनयना पद्मराग समप्रभा पंचप्रेत सनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञान घनरूपिणी ध्यान ध्यातृ ध्येय रूपा धर्मा धर्म विवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविंद रूपिणी संहारिणी रुद्ररूपा तिरोधान करीश्वरी सदाशिवानुग्रहदा पंचकृत्य परायणा भानुमंडल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्म कीट जननी वर्णाश्रम विधायिनी निजाज्ञा रूप निगमा पुण्या पुण्य फलप्रदा श्रुति सीमंत सिंदूरी कृत पादाब्ज धूलिका सकलागम संदोह शुक्ति संपुट मौक्तिका पुरुषार्थ प्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिका नादि निधना हरिब्रह्मेन्द्र सेविता नारायणी नादरूपा नामरूप विवर्जिता रिंकारी रीमती रद्या हेयोपादेय वर्जिता राजा राजर्चिता राज्ञी रम्या राजीवलोचना रंजनी रमणी रस्या रणत्किंकिणी मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलंपटा काम्या काम कलारूपा कदम्ब कुसुम प्रिया कल्याणी जगती कंदा करुणा रससागरा कलावती कलालापा कांता कादंबरी प्रिया रदा वामनयना वारुणी मद बिह्वला विश्वाधिका वेद विद्या विंध्याचल निवासिनी विधात्री वेद जननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञ पालिनी क्षय वृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वन्द्या वन्दारु जनवत्सला वाग्वादिनी वामकेशी वह्नि मंडलवासिनी भक्तिमत्कल्पलतिका पशुपाश विमोचिनी संहृता शेष पाषांडा सदाचार प्रवर्तिका तापत्रयाग्निसंतप्ता समाह्लादन चंद्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पदलक्ष्यार्था चिदेक रसरूपिणी स्वात्मानंद लवीभूत ब्रह्माद्यानंद संततिः परा प्रत्यद्वितीरूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानस हंसिका कामेश्वर प्राणनाडी कृतज्ञा काम पूजिता शृंगार रस संपूर्णा जया जालंधर स्थिता उड्डाण पीठ निलया बिंदु मंडलवासिनी रहो याग क्रमाराध्या रहस्तर्पण तर्पिता सद्यः प्रसादिनी विश्व। साक्षिणी साक्षिवर्जिता। षडङ्ग देवतायुक्ता षाङ्गुण्य परिपूरिता नित्यक्लिन्ना निरूपमा निर्वाण सुखदायिनी नित्या षोडशिका रूपा श्रीकण्ठार्ध शरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूल प्रकृतिरव्यक्ता व्यक्ता व्यक्त स्वरूपिणी व्यापिनी विविधाकारा विद्या विद्या स्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमुदी भक्तहार्द्र तमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टिष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिच्चक्तिशचेतना रूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवृन्द निषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीम महिमा नित्य यौवना मदशालिनी मदधूर्णीतरत्ताक्षी मदपाटलगण्डभुः चन्दनद्रवदग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकूला कुलेश्वरी कूलकुण्डालया कौल मार्गतत्परसेविता कुमार गणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिः स्वस्ति मति कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नन्दिनी सुभ्रुः शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धि चक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादि प्रहरणा वदनैक समान्विता पायसान्न प्रिया त्वक्स्था पशुलोक भयङ्करी अमृतादि महाशक्ति संवृता डाकिनीश्वरी अनाहताब्ज निलया श्यामा भावदनद्वया द्रंष्ट्रोज्ज्वलाक्षमालादि धरारुधिर संस्थिता कालरात्र्यादिशक्त्यौघ वृता स्निग्धोदनप्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्ज निलया वदनत्रय संयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडान्न प्रीतमानसा समस्त भक्त सुखदा कालिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्र मनोहरा शूलाद्यायुध संपन्ना पीतवर्णातिगर्विता मेदोनिष्ठा मधुप्रीता बन्धिन्यादि समन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अंकुशादि प्रहरणा वरदादि निषेविता मुद्गोदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्ति समन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ल संस्थिता सर्वतोमुखी सर्वौदन प्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिः स्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्ध मोचिनी बन्धुरालका विमर्श रूपिणी विद्या वियदादि जगत्प्रसुः सर्वव्याधि प्रशमनी सर्वमृत्यु निवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्ष निषेविता ताम्बूल पूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्रादिवासनालभ्या महाप्रलय साक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माद्वीपानालसामत्ता मातृकावरणरूपिणी महाकैलासनिलया मृणाल मृदुदुर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या। श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकुटा कामकोटिका कटाक्ष किंकरी भूत कमला कोटिसेविता शिरस्थिता चंद्रनिभा बालस्थेन्द्र धनुप्रभा हृदयस्था रवि प्रख्या त्रिकोणांतर दीपिका दाक्षायणी दैत्यहंत्री तक्षयज्ञ विनाशिनी दरांदोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर् गोमाता गोजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतीपन्मुख्यराकान्त तिथिमण्डलपूजिता कलात्मिका कलानाथ काव्यालाप विनोदिनी समाचार रमावाणी सभ्यदक्षिण सेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेक कोटि ब्रह्मांड जननी दिव्य विग्रह क्लिंकारी केवला गुह्या कैवल्य पददायिनी त्रिपुरा जगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूर तिलकाञ्चिता उमा शैलेन्द्र तनया गौरी गन्धर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ज्ञानगम्या परिच्छेद्या ज्ञानदा ज्ञान विग्रहा सर्ववेदान्त संवेद्या सत्यानंद स्वरूपिणी लोपामुद्रार्चिता लीला क्लृप्त ब्रह्मांड मंडला अदृश्या दृश्यरहिता विज्ञात्री वेदवर्जिता योगिनी योगदा योग्या योगानंदा युगंधरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसुद्रूपधारिणी अष्टमूर्तिरजाजैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मिक्य स्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानंदा बलिप्रिया भाषारूपा बृहत्सेना भावा भाव विवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्य दायिनी राज्यवल्लभा राजत्कृपा राजपीठ निवेशित निजाश्रिता राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी साम्राज्यदायिनी सत्य संधा सागर मेखला दीक्षिता दैत्यशमनी सर्वलोक वशंकरी सर्वार्थदात्री सावित्री सच्चिदानंद रूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुह्यांबा गुह्यरूपिणी सर्व उपाधि विनिर्मुक्ता सदाशिव पतिव्रता संप्रदायेश्वरी साध्वी गुरुमंडल रूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणांबा गुह्यकाराध्या कोमलांगी गुरुप्रिया स्वतंत्रा सर्वतंत्रेशी दक्षिणामूर्तिरूपिणी सनकादि समाराध्य शिवज्ञान प्रदायिनी चित्कलानंद कलिका प्रेम रूपा प्रियंकरी नाम पारायण प्रीता नंदी विद्या नटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्य प्रियालयकरी लज्जारंभा दिवंदिता भवदाव सुधा वृष्टिः पापारण्य दवानला दौर्भाग्य तूलवातूला जराध्वांत रविप्रभा भाग्याब्धि चंद्रिका भक्त चित्तकेकी घना घना रोग पर्वत दंभोलीर मृत्युदारु कुठारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चंडिका चंड मुंडसूरा निषोदिनी क्षराक्षरात्मिका सर्व लोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यंबका त्रिगुणात्मिका स्वर्गा पर्व गदा शुद्धा जपा पुष्प निभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुम प्रिया महती मेरु निलया मंदार कुसुम प्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्तंड भैरवाराध्या मंत्रिणे न्यस्तराज्यतुः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानंदरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी कलानिधि काव्यकला रसज्ञा रसशेवधिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परं ज्योति परं धाम परमाणु परात्परा। पाशहस्ता पाशहंत्री परमंत्र विभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसुः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी। छन्दः सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदार कीर्तिरुद्दाम वैभवा वर्णरूपिणी। जन्म मृत्यु जरा तप्त जन विश्रान्तिदायिनी। सर्वोपनिषददृष्टा शान्त्यतीत कलात्मिका। गंभीरा गगनान्तस्था गर्भिता गानलोलुपा। कल्पना रहिता काष्ठा कान्ता कान्तार्ध विग्रहा। कार्यकारण निर्मुक्ता कामकेली तरंगिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा रामा सुधाश्रुतिः। संसार पङ्क निर्मग्न समुद्धरण पण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनिनिलया कूटस्था कूलरूपिणी। वीरगोष्ठिप्रिया वीरा नैष्कर्म्या नादरूपिणी। विज्ञान कलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी। सामगान प्रिया सौम्या सदाशिव कुटुम्बिनी। सव्याप सव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता। चैतन्यार्घ्य समाराध्या चैतन्य कुसुम प्रिया। सदोदिता सदा तुष्टा तरुणादित्य पाटला। दक्षिणा दक्षिणाराध्या दरस्मेर मुखाम्बुजा। कौलिनी केवलानर्घ्य कैवल्य पददायिनी। स्तोत्र प्रिया स्तुतिमती श्रुति संस्तूत वैभवा। मनस्विनी मानवती महेशी मंगलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पंचयज्ञ प्रिया पंच प्रेतमञ्चाधिशायिनी। पंचमी पंचभूतेशी पंचसंख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधर सुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धुक कुसुम प्रख्या बाला लीला विनोदिनी। सुमंगली सुखकरी सुवेशाढ्या सुवासिनी। सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा। बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनघाद्भूतचारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासातिशयज्ञाता षड्ध्वातीतरूपिणी। अव्याज करुणामूर्तिरज्ञानध्वान्तदीपिका। अबालगोपविदिता सर्वानुलङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक रूपिणी ललिताम्बिका। एवं श्रीललिता देव्यां नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवागत्स्य संवादे श्रीललिता सहस्रनाम स्तोत्रकथनं सम्पूर्णम्। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै नमस्तस्यै नमस्तस्यै। नमो नमः।